हरि ओम नमः सर्वेभ्यः अद्य एकादशमी कक्षार्थं सर्वेभ्यः स्वागतम् वेलकम यू ऑल फॉर द 11th सेशन ऑन ऑनलाइन संस्कृत क्लासेस अद्यतन पाठात् पूर्वम् एकवारं ह्यस्तन कक्षायाः पुनस्मरणं कुर्मः ह्यस्तन कक्षा आसीत् दशमी कक्षा सो तस्य स्मरण पुनस्मरणं वयं कृत्वा वयम् अद्यतनपाठं वयं पठामः यः वयं भूतकालस्य प्रयोगं वयं दृष्टवन्तः इत्युक्ते बालकः गच्छति वर्तमानकालः बालकः गतवान् सीता गतवती वैद्यः गतवान् बालिका गतवती अनन्तरं तेषां बहुवचनरूपाणि अपि अस्माभिः दृष्टानि उदाहरणं रामाः गतवन्तः सीताः गतवत्यः वैद्याः गतवन्तः वैद्य सीता बालिकाः गतवत्यः अनन्तरं यदा अहम् इत्यस्य प्रयोगः भवति तत्र गतवान् गतवती एतयोः प्रयोगः अपि भवति उदाहरणम् अहं गतवान् अहं गतवती अनन्तरं तथैव वयम् इत्यत्र अपि वयं गतवन्तः वयं गतवत्यः एवं वयं दृष्टवन्तः अनन्तरं यः भविष्यत्कालस्य विषये अपि वयं पठितवन्तः उदाहरणं सर्वे एकवचनरूपाणि रूपेभ्यः उदाहरणं रामः गच्छति वर्तमानकालः रामः गमिष्यति इति भविष्यत्कालः अत्र गच्छति इत्यस्य भविष्यत्कालरूपमस्ति गमिष्यति लिखति लेखिष्यति मिलति मेलिष्यति एवं वयं दृष्टवन्तः अनन्तरं रामः गमिष्यति सीता गमिष्यति यानं गमिष्यति एवं दृष्टवन्तः अनन्तरं बहुवचने अपि रामाः गमिष्यन्ति सीताः गमिष्यन्ति यानानि गमिष्यन्ति अत्र गमिष्यति गमिष्यन्ति एवं रूपाणि सिद्ध्यन्ते अनन्तरं अहम् इत्यत्र अहं गमिष्यामि अहं गच्छामि इति वर्तमानकालरूपम् अस्ति अहं गमिष्यामि इति भविष्यत्कालरूपम् अस्ति तथैव वयं गच्छामः इति वर्तमानरूपं वयं गमिष्यामः इति भविष्यत्कालस्य रूपम् सो एवं वयं अभ्यासमपि वयं कृतवन्तः ह्यः भविष्यत्कालस्य विषये यत् अस्मिन् विषये अद्यापि वयं किञ्चित् विस्तारेण दृष्ट्वा वयम् अग्रिमविषयं पठामः अनन्तरं यदि तर्हि इत्यस्मिन् विषये अपि वयं पठितवन्तः उदाहरणं यदि वृष्टिः अस्ति तर्हि छत्रं नयामि इति वयं दृष्टवन्तः उदाहरणम् अनन्तरं यदि परीक्षा अस्ति तर्हि बालकः पठति यदि भानुवासरः अस्ति तर्हि कार्यालयस्य विरामः भवति एवं बहूनि उदाहरणानि अस्माभिः दृष्टानि अनन्तरं वयम् अभ्यासमपि एतस्य अभ्यासमपि वयं कृतवन्तः अनन्तरं च अपि इति एव एते चत्वारः शब्दाः अस्माभिः दृष्टाः उदाहरणं रामः लक्ष्मणः सीता च वनं गतवन्तः तथैव माता देवालयं कार्यालयं देवालयं वाटिकां च गतवती एवम् उदाहरणानि दृष्टवन्तः वयम् अनन्तरम् अपि इत्यत्र बालकः श्लोकम् अपि पठति अनन्तरं बालकः अपि श्लोकं पठति एवं वयम् उदाहरणानि दृष्टवन्तः अनन्तरम् इति वन्दे मातरम् इति सैनिकाः वदन्ति अनन्तरं शीघ्रं गच्छतु इति पिता वदति सम्यक् खादतु इति माता वदति एतादृशानि उदाहरणानि अस्माभिः दृष्टानि अनन्तरम् एव इत्यत्र इत्यस्य उदाहरणानि अपि वयं दृष्टवन्तः उदाहरणं बालकः श्लोकं पठति बालकः श्लोकम् एव पठति अनन्तरं बालकः एव श्लोकं पठति
एवं बहूनि उदाहरणानि वयं दृष्टवन्तः। अनन्तरम् अत्र तः पर्यन्तं तः पर्यन्तं यत्र कुत्र फ्रम् टिल् इति उपयोगं कुर्मः तत्र तः पर्यन्तम् एतस्य उपयोगं कर्तुं शक्नुमः। उदाहरणम् अहं षड्वादनतः सप्तवादनपर्यन्तं योगासनं करोमि एवं कर्तुं शक्नुमः। अनन्तरं अष्टवादनतः नववादनपर्यन्तं भोजनं करोमि अल्पाहारं करोमि। अनन्तरं नववादनतः दशवादनपर्यन्तं विद्यालयं गच्छामि। सो एवम् उदाहरणानि वयं दृष्टवन्तः। अनन्तरम् एते सर्वे विषयाः अपि अस्माकम् अभ्यासपुस्तके एकचत्वारिंशत् पुटसङ्ख्यातः षट् चत्वारिंशत् पुटसङ्ख्यापर्यन्तं सन्ति। सो तावदेव अद्यतनपुनःस्मरणम्। अनन्तरं भविष्यत्कालस्य विषये किञ्चित् चर्चां कृत्वा वयम् अग्रे गच्छामः। यः अस्माभिः दृष्टं रामः वैद्यः शुनकः सः एषः कः भवान् एते सर्वे शब्दाः अपि पुल्लिङ्गशब्दाः। अनन्तरं सीता बालिका नदी सा एषा का भवति एते सर्वे शब्दाः अपि स्त्रीलिङ्गशब्दाः। अनन्तरम् अत्र नपुंसकलिङ्गे यानं मित्रं शब्दद्वयमस्ति एते शब्दे अपि नपुंसकलिङ्गशब्द एव। अत्र एते शब्दाः सर्वे अपि एकवचनरूपाणि अत्र सर्वाणि रूपाणि अपि एकवचनरूपाणि। अत्र भविष्यत्काले यदि एकवचनरूपं भवति तस्य रूपं गमिष्यति इति भवति। उदाहरणं रामः गच्छति रामा गोस् अण्ड् रामः गमिष्यति रामा विल् गो। तथैव वैद्यः गच्छति वैद्या विल् गोस् अण्ड् वैद्यः गमिष्यति वैद्या विल् गो। सीता गच्छति सीता गोस् अण्ड् सीता गमिष्यति सीता विल् गो। तथैव यानं गच्छति यानं गमिष्यति या द वेहिकल् विल् गो। सो एतानि उदाहरणानि वयं दृष्टवन्तः। अनन्तरं एतेषां बहुवचनरूपाणि अत्र अधः दत्तानि सन्ति। उदाहरणं रामः इत्यस्य बहुवचनं रामाः वैद्यः वैद्याः शुनकः शुनकाः। अनन्तरं सः ते एषः एते कः के। तथैव स्त्रीलिङ्गे अपि सीता सीताः सा ताः बालिका बालिकाः एषा एताः नदी नद्यः का काः भवती भवत्यः। तथैव यानं यानानि मित्रं मित्राणि। सो एतानि सर्वाणि रूपाणि अपि बहुवचनरूपाणि। अत्रापि भविष्यत्कालरूपम् अस्ति गमिष्यन्ति। अत्र वर्तमानकाले इन् द प्रसेण्ट् टेन्स् वी विल् से रामाः गच्छन्ति भविष्यत्काले रामाः गमिष्यन्ति। रामाः गच्छन्ति प्रसेण्ट् टेन्स् फार्म् राम् आल् रामास् आर् गोयिङ्ग्। रामाः गमिष्यन्ति आल् रामास् विल् गो। तथैव सीताः गच्छन्ति आल् सीतास् आर् गोयिङ्ग्। सीताः गमिष्यन्ति आल् सीतास् विल् गो। यानानि गच्छन्ति वेहिकल्स् आर् गोयिङ्ग्। यानानि गमिष्यन्ति वेहिकल्स् विल् गो। तथैव अत्र अहम् इत्यत्र भविष्यत्कालरूपमस्ति गमिष्यामि अहं गमिष्यामि अहं श्वः देवालयं गमिष्यामि अहं श्वः मन्दिरं गमिष्यामि अहं श्वः पत्रं लेखिष्यामि एवम् उदाहरणानि भवन्ति। अनन्तरम् अत्र वयम् इत्यत्रापि गमिष्यामः इति प्रयोगः भवति। वयं श्वः देवालयं गमिष्यामः वि विल् गो टु टेम्पल् टुमारो। वयं श्वः मन्दिरं गमिष्यामः वयं श्वः वाटिकां गमिष्यामः वि विल् गो टु गार्डन् टुमारो। सो तावदेव वयं यः वयम् अस्माभिः दृष्टानि। अस्तु अद्यतन अग्रिमविषयः अस्ति
आरभ्य आरभ्य इत्यस्य आंग्ल अर्थः अस्ति स्टार्टिंग फ्रॉम इति अत्र उदाहरण द्वारा वयम अवगच्छामः अत्र अद्य आरभ्य अहम् संस्कृतं पठामि ई रीड संस्कृतं फ्रॉम स्टार्टिंग फ्रॉम टुडे सो अद्य आरभ्य सो यत्र अद्य श्वः परश्वः प्रपरश्वः यः परयः प्रपरयः एवं भवति तत्र तः इति न भवति अद्यतः अहं संस्कृतं पठामि इति न वदामः अद्य आरभ्य अहं संस्कृतं पठामि श्वः आरभ्य अहं देवालयं गच्छामि अथवा देवालयं गमिष्यामि यः आरभ्य अहं योगासनं करोमि एवं वक्तुं शक्नुमः अत्र उदाहरणानि वयं पश्यामः श्वः आरभ्य बालकः विद्यालयं गमिष्यति बालकः विद्यालयं गमिष्यति बाय विल गो टू स्कूल तथैव अत्र श्वः बालकः विद्यालयं गमिष्यति टुमारो बाय विल गो टू स्कूल तथैव श्वः आरभ्य विद्यालयं गमिष्यति फ्रॉम स्टार्टिंग फ्रॉम टुमारो बाय विल गो टू स्कूल इत्युक्ते पूर्वं बालकः विद्यालयं न गतवान् अद्य अपि न गच्छति श्वः आरभ्य एव बालकः विद्यालयं गमिष्यति इति अर्थः सो ई डिडन्ट् गो यस्टर्डे आर् ई डिडन्ट् गो बिफोर् नौ आर् ईस् नाट् गोयिङ्ग् रैट् नौ ई विल् स्टार्ट् गोयिङ्ग् फ्रम् टुमारो अतः श्वः आरभ्य बालकः विद्यालयं गमिष्यति अन्य अग्रिम उदाहरणमस्ति यः आरभ्य विद्यालयस्य विरामः अस्ति विद्यालयस्य विरामः अस्ति द स्कूल् हालिडेस् आर् देर् अण्ड् यः विद्यालयस्य विरामः यः आरभ्य विद्यालयस्य विरामः अस्ति स्टार्टिङ्ग् फ्रम् यस्टर्डे द स्कूल् हालिडेस् आर् देर् दट् मीन्स् स्टिल् स्कूल् हालिडेस् आर् गोयिङ्ग् आन् बट् इट् हालिडेस् स्टार्टेड् फ्रम् यस्टर्डे सो आरभ्य सामान्यतया यदा कालवाचकशब्दाः भवति तत्र आरभ्य इत्यस्य प्रयोगः भवति वेर् एवर् वि वाण्टेड् टु से आर् स्पेसिफै द टैम् रिलेटेड् वर्ड्स् लैक् अद्य श्वः यः देन् वि केन् यूस् आरभ्य तथैव जनवरि प्रथमदिनाङ्कात् आरभ्य संस्कृतकक्षा भविष्यति सो वि केन् से ईवन् लैक् दट् सो दट्स् आल् वित् आरभ्य कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति अत्र अग्रिमविषयः यदा तदा आङ्ग्लभाषया वेन् देन् इति वक्तुं शक्नुमः अत्र उदाहरणैः वयम् अवगच्छामः यानं मम नगरम् आगमिष्यति क्षम्यतां भवान् मम नगरम् आगमिष्यति यु विल् कम् टु मै टौन् भवान् मम गृहम् आगच्छतु यु कम् टु मै होम् सो देर् आर् टु सेण्टेन्सस् वाक्यद्वयमस्ति अत्र यदा भवान् मम नगरम् आगमिष्यति तदा भवान् मम गृहं नयतु आगच्छतु वेन् यु कम् टु मै टौन् देन् यु कम् टु मै होम् सो यदा भवान् मम नगरम् आगमिष्यति तदा भवान् मम गृहम् आगच्छतु वेन् यु कम् टु मै टौन् देन् यु कम् टु मै होम् बेसिकलि मम गृहमपि आगच्छतु इति वक्तुं शक्नुमः अग्रिम उदाहरणं वयं काश्मीरं गतवन्तः वि वेन् टु काश्मीर् तत्र बहु शैत्यम् आसीत् देर् वास् मोर् कोल्ड् यदा वयं काश्मीरं गतवन्तः तदा तत्र बहु शैत्यम् आसीत् when we went to kashmir there was more cold so here basically yada tada is to compare the time when this particular action is happening the another action was also there like when we were visiting kashmir the cold was there and similarly aham bhavatah griham agatavan bhavan bhavatah grihe na aasit अहं भवतः गृहम् आगतवान् ऐ केम् टु युवर् हौस् अण्ड् भवान् भवतः गृहे न आसीत् यु आर् नाट् देर् अट् युवर् हौस्
अत्र यदा अहं भवतः गृहं आगतवान् व्हेन आई केम टू योर हाउस तदा भवान् भवतः गृहे न आसीत् दट टाइम यू आर नॉट देयर एट योर होम तथैव अहं बालकः आसम् अहं संस्कृतं पठितवान् अहं बालकः आसम् ऐ वास् बालक अहं संस्कृतं पठितवान् ऐ रेड संस्कृतं अत्र यदा अहं बालकः आसम् तदा अहं संस्कृतं पठितवान् व्हेन ऐ वास् किड व्हेन ऐ वास् चाइल्ड देन ऐ वास् ऐ स्टडीड संस्कृतं यदा अहं बालकः आसम् तदा अहं संस्कृतं पठितवान् तथैव अन्तिम उदाहरणम् अस्ति नववादनं भविष्यति संस्कृतकक्षा भविष्यति नववादनं भविष्यति 9 o'clock will come and संस्कृतकक्षा भविष्यति संस्कृत क्लास विल बी देयर यदा नववादनं भविष्यति तदा संस्कृतकक्षा भविष्यति when there is a 9 o'clock then there will be a संस्कृत क्लास so here यदा तदा will be used to specify the link between two sentences with respect to time so any questions on this before we get started with the next one अग्रिम विषयः अस्ति संख्यासु लिंगभेदः there are genders in the numbers सो वयं पश्यामः पूर्वमेव वयं जानीमः संख्याः वी ऑलरेडी नो द नंबर्स एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश अत्र संख्याम् उपयुज्य अपि वाक्यरचनं कर्तुं वयं शक्नुमः यदा यथा पञ्च बालकाः सन्ति उदाहरणं पञ्चबालकाः सन्ति पञ्चबालिकाः सन्ति पञ्चपुस्तकानि सन्ति तथैव षट् बालकाः सन्ति षट् बालिकाः सन्ति षट् पुस्तकानि सन्ति सप्त बालकाः सन्ति सप्त बालिकाः सन्ति सप्त पुस्तकानि सन्ति अनन्तरं अष्ट बालकाः सन्ति अष्ट बालिकाः सन्ति अत्र सन्ति एव नास्ति अष्ट बालिकाः गच्छन्ति पञ्चपुस्तकानि अष्टपुस्तकानि सन्ति अस एवं वयम् उदाहरणानि दृष्टवन्तः अत्र पञ्च आरभ्य पञ्च षट् सप्त तत्र लिङ्गभेदः नास्ति पञ्चबालकाः पञ्चबालिकाः पञ्चपुस्तकानि अत्र पञ्च इति तत्र भेदः नास्ति सो वि देर् इस् नो डिफ़रेन्स् इन् द पञ्च विन् वि यूस् वित् डिफ़रेण्ट् जेण्डर्स् लैक् पञ्चबालकाः we use pancha only for balakaah balikaah pustakani parantu atra etaah chatvaraah sankhyaah santikalu atra linga bhedah asti so there is a gender difference when we use these four numbers there is a gender difference we cannot use chatvari balakaah chatvari balikaah chatvari pustakani we cannot use so there is a little change happens in the number based on the gender so vayam pashyamah kidrusha parivartanam bhavati iti atra udaharanam asti ekam itasya itasyaah sankhyaah parivartanam asti ekah balakah ekah iti pulinga shabdah ekah balakah eka balika ekam pustakam अत्र एकः अत्र एकः बालकः एकः वृक्षः एकः ग्रामः एकः देवालयः एकः विद्यालयः एवं भवति तथैव एका बालिका एका महिला एका नर्तकी एका वाटिका एका पाठशाला एवम् एका इति स्त्रीलिङ्गे शब्दः अस्ति अनन्तरं नपुंसकलिङ्गे एकं पुस्तकम् एकं द्वारम् एकं गृहम् एकं पुष्पम् एवम् एकम् इति प्रयोगः भवति अनन्तरं द्वे इत्यत्र द्वयम् इति वयं योजयामः सर्वत्र बालकद्वयं टु बाय्स् पुरुषद्वयं टु मेन्
अंड विद्यालय द्वयम् टू स्कूल देवालय द्वयम् टू टेंपल अंड वाटिका क्षम्यतां मार्ग द्वयम् टू रोड्स लाइक दैट वी कैन यूज द्वयम् एज अ सफिक्स फॉर ऑल द पुल्लिंग शब्दास नॉट ओनली फॉर पुल्लिंग शब्दास बट आल्सो फॉर ऑल जेंडर्स लाइक एग्जांपल बालिका द्वयम् टू गर्ल्स वाटिका द्वयम् टू गार्डन्स शाला द्वयम् टू स्कूल पाठशालास अंड पुस्तक द्वयम् टू बुक्स द्वार द्वयम् टू डोर्स नेत्र द्वयम् टू टू आईज पुष्प द्वयम् टू फ्लावर्स सो इफ यू सफिक्स विथ द्वयम् देन वी इट मीन्स दट इट्स अ सेट ऑफ टू अंड फॉर त्रीणि अत्र भेदः अस्ति त्रयः बालकः बालकाः त्रयः पुरुषाः त्रयः देवालयाः त्रयः ग्रामाः त्रयः मार्गाः एवं त्रयः इत्यस्य प्रयोगः भवति स्त्रीलिङ्गे तिस्रः इति भवति तिस्रः बालिकाः तिस्रः महिलाः तिस्रः तिस्रः शाटिकाः तिस्रः शालाः सो वेर एवर वी एनकाउंटर स्त्रीलिंग वर्ड्स इन नंबर थ्री वी हैव टू यूज तिस्रः तथैव त्रीणि इत्युक्ते त्री त्रीणि पुस्तकानि त्रीणि नेत्राणि त्रीणि द्वाराणि त्रीणि गृहाणि त्रीणि पुष्पाणि सो लाइक द त्रीणि वी कैन यूज विथ नपुंसकलिंग वर्ड्स सो हियर त्रयः तिस्रः त्रीणि तथैव चत्वारि इत्यत्र चत्वारः बालकाः फोर बॉयज चत्वारः पुरुषाः फोर मेन चत्वारः देवालयाः फोर टेंपल्स चत्वारः विद्यालयाः फोर स्कूल्स चत्वारः मार्गाः फोर रोड्स तथैव स्त्रीलिंगे चतस्रः चतस्रः बालिकाः फोर गर्ल्स चतस्रः महिलाः फोर लेडीज चतस्रः शालाः फोर स्कूल्स चतस्रः वाटिकाः फोर गार्डन्स इन द न्यूटर इट विल बी चत्वारि पुस्तकानि चत्वारि युतकानि शेड्स चत्वारि द्वाराणि डोर्स चत्वारि गृहाणि हाउसेस अंड चत्वारि पुष्पाणि फोर फ्लावर्स सो लाइक दैट हियर चत्वारः चतस्रः चत्वारि एवं भवति सो जस्ट रिपीटेशन हियर फॉर एकम इट विल बी एकः एका एकम फॉर द्वे इट विल बी ऑलवेज द्वयम् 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 एट द एंड अंड फॉर त्रीणि इट विल बी त्रयः तिस्रः त्रीणि एवं भवति चत्वारि फॉर चत्वारि इट विल बी चत्वारः चतस्रः चत्वारि अनन्तरं पञ्च आरभ्य तत्र भेदः नास्ति पञ्च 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 षट् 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 सप्त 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 इवन् सहस्रबालकाः सन्ति सहस्रबालिकाः सन्ति सहस्रपुस्तकानि सन्ति एवमेव भवति सो द नेक्स्ट् थिङ्ग् इस् हौ डु वि यूस् वर्ब्स् वित् दीस् फार्म्स् एक्साम्पल् एकः बालकः अस्ति एका बालिका अस्ति एका बालिका गच्छति एका बालिका गायति एकं पुस्तकम् अस्ति एकं यानम् आगच्छति सो इफ् यु सी हियर् गच्छति आगच्छति गायति अस्ति आल् दीस् आर् सिङ्गुलर् फार्म्स् अण्ड् सिमिलर्लि फर् टू आल्सो वि केन् फर् फस्ट् टू सेट्स् फर् दिस् एकः एका एकम् अनन्तरं द्वयं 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 For these two sets, we can use ekavachana rupams of kriyapadams. Example, balaka dvayam asti, there are two boys. Balika dvayam asti, there are two girls. Pustaka dvayam asti, there are two books. Tathaiva vidyalaya dvayam asti, there are two schools. Purusha dvayam asti, there are two men. And marga dvayam asti, there are two roads.
तथैव बालकद्वयं विद्यालयं गच्छति. सो देयर आर टू बॉयज गोस टू स्कूल. तथैव बालिकाद्वयं गीतं गायति. अत्र गायन्ति विल नॉट बी देयर. वी माइट से इन इंग्लिश इफ देयर इज अ टू एंड अबव इट विल बी प्लूरल, बट हियर एज वी यूज द्वयम् इट बिकम्स सिंगुलर. द रीजन इज द व्हेन वी यूज द्वयम् इट मीन्स ए सेट ऑफ टू. सो हियर ए सेट इज अ सिंगुलर. फॉर एग्जांपल बालकद्वयम् ए सेट ऑफ टू बॉयज. सो ए सेट ऑफ टू बॉयज द कंप्लीट सेट इटसेल्फ इज अ सिंगुलर. सो दैट इज व्हाई एकवचनम इज वैलिड हियर. सो बालकद्वयम् देवालयं गच्छति, बालिकाद्वयं गीतं गायति, पुस्तकद्वयं अस्ति. अनन्तरम् अत्र त्रीणि आरभ्य, त्रीणि चत्वारि पञ्च आरभ्य सर्वे संख्याः अपि बहुवचने भवति. त्रयः बालकाः सन्ति, तिस्रः बालिकाः गायन्ति, त्रीणि पुस्तकानि सन्ति, तथैव चत्वारः बालकाः गच्छन्ति, चतस्रः बालिकाः गायन्ति, चत्वारि पुस्तकानि सन्ति, तथैव पञ्च बालकाः पठन्ति, पञ्च बालिकाः नृत्यन्ति, पञ्च पुस्तकानि सन्ति. अत्र आल्वेस् नृत्यन्ति, गच्छन्ति, आगच्छन्ति, सन्ति. सो आल् दीस् आर् द बहुवचन प्लूरल् फार्म्स्. सो फ्रम् थर्ड् आन्वर्ड्स् वी केन् यूस् प्लूरल् फार्म्स्. फर् फस्ट् टु we have to use the ekavachana forms. So that is all for genders in the numbers. So any questions we can clarify, and we will try to do some exercises on this. So if you see this dvayam, trayam, chatushtam, panchakam, shashtakam, so all these are a set of 3, 4, 5. Whenever we use these numbers, it will be considered as singular. Balakas chatushtam asti, बालक शतकम अस्ति, 100 बॉयज आर देयर. बट वी विल नॉट गोइंग टू दैट लेवल. ओनली फॉर टू वी विल यूज एस द्वयम्. अत्र अग्रिम विषयः अस्ति तृतीया इति, इत्युक्ते आंग्लभाषा इंस्ट्रूमेंटल केस इति वयं वदामः. वयं उदाहरणेन वयं एतस्य अवगमनं वयं प्राप्नुमः. अत्र उदाहरणम् अस्ति सः कार्यं करोति. He does the work. Saha hastena karyam karoti. He does work with his hands. Tate anantaram balakaha pustakani nayati. Boy carries the books. Balakaha syutena pustakani nayati. Boy carries books with bag. In the bag, through bag he is carrying the books. And sauchikaha सीवन यंत्रेण वस्त्रं सीव्यति. सौचिकः वस्त्रं सीव्यति. टेलर स्टिचेस द क्लॉथ. सौचिकः सीवन यंत्रेण वस्त्रं सीव्यति. सीव्यति शी स्टिचेस द क्लॉथ यूजिंग द टेलरिंग मशीन. एंड बालिका चमसेन मधुरं खादति. बालिका ईट्स स्वीट with spoon. So here hastaha, syutaha, sivana yantram, chamasaha. So these four items are the they are all instruments to do a particular action, like for doing some act, karyam karoti. Here to do some work, the hands are the tools. And similarly for carrying the books, the bag is the tool. And similarly for stitching the cloth, the tailoring machine is the tool. And maduram, for eating the sweet, the spoon is the tool. So here bag, kshamyatam, hand, bag, the machine and spoon, they are all the tools to do particular action. So whenever we want to say some tools, then we have to use these forms, like hastaha becomes astena, syutaha becomes syutena, sivana yantram becomes sivana yantrena, chamasaha becomes chamasena. And similarly, if the tool is feminine, the next example is mitram chashakena chayam pibati.
The friend drinks tea using a glass. So the, all these are the masculine and neuter words. For all masculine neuter words, we will suffix with ana to specify that thing is a tool. And second thing is, if it is the feminine words like dvichakrika, it becomes dvichakrikaya. Like example, Lata dvichakrikaya vidyalayam gacchati. Lata vidyalayam gacchati. Lata goes to school. Lata dvichakrikaya vidyalayam gacchati. Lata goes to school with a two-wheeler. And similarly, Pita kunchikaya talam udgatayati. Father opens the door, opens the lock using the key. So here key is the tool. And in the previous example, she goes to school. For going, the two-wheeler is the tool. And next is Sauchikaha Kartarya Vastaram Kartayati. So Vastaram Kartayati, she cuts the he cuts the cloth using the scissor. So scissor is the tool. So for that we will be modifying the form, like Kartari becomes Kartarya. And similarly, Balakaha Ankanya Chitram Likhati. Balakaha Chitram Likhati. Boy writes the picture. And Balakaha Ankanya Chitram Likhati. He writes picture with pencil. And these are the forms. If you see the all masculine and neuter forms, we'll suffix with ana to specify it is a tool. And similarly for feminine forms, we'll suffix with ya to specify it is a tool. Like divichakrikaya, kunchikaya, kartarya, ankanya, evam bhavati. Atra kanichana udaharanani santi. Ramaha ramena, balakaha balakena, sikshakaha sikshakena, devaha devena, phalam phalena, pustakam pustakena, chitram chitrena, and saha will become tena, and bhavan becomes bhavata. So all these are either pulinga or napumsakalinga words. And similarly for strilinga, it will be sita sitaya, like divichakrika divichakrikaya. Similarly sita sitaya, mala malaya, patrika patrikaya, devi devya, lekhani lekhanya, nartaki nartakya, and sa becomes taya, and bhavati becomes bhavatya. So all these are feminine forms. And for aham, it will be maya. So we will see where we will use saha, tena, taya, bhavata, bhavatya, maya. These words where we will use, that we will see little later. The certain examples are there. Example, aham hastena likami, aham dandena tadayami, aham mukena vadami, aham divichakrikaya gacchami, aham nasikaya jigrami, aham angulya darshayami. So these are the sample words. And similarly, little longer words, like longer sentences we can frame using this, like saha jalena snanam karoti, he takes bath with water. And balaha chamasena kshiram pibati, he drinks milk using spoon. And Ramaha hastena chitram nayati, Rama carries picture using hands. Shrishaha phenakena vastaram kshalayati, Shrisha washes the cloths using the soap. And Sita khedena pustakam patati, Sita reads the book with sadness. So shall we do some, if you have any questions, let us clarify. And also we'll try to frame certain few sentences using this. So wherever we have, like example, Preeti or Kedaha, Santoshaha, Dukkaha. So wherever we say this kind of bhavas, we will be using these forms, like Dukkaha becomes Dukkena, Kedaha becomes Kedena, Santoshaha becomes Santoshena, Balakaha Santoshena Madhuram Kadati.
बालकः दुःखेन पठति, सीता खेदेन पुस्तकं पठति, अनन्तरं प्रीति बिकम्स् प्रीत्या अण्ड् कृपा बिकम्स् कृपया. सो भवान् कृपया करोतु, यु डू इट् वित् कृपा. सो दट्स् ए रेग्युलर् एक्साम्पल् विल् बि यूसिङ्ग्, कृपया, प्रीत्या, खेदेन. सो आल् दीस् फार्म्स् विल् बि यूसिङ्ग् इट्. अत्र अग्रिमविषयः अस्ति सः विना इति, आङ्ग्लभाषया वित् वितौत् इति वदामः. अत्र रामः रावणेन सह युद्धं कृतवान्. रामः युद्धं कृतवान्. राम दिड् द फैट् अण्ड् रामः रावणेन सह युद्धं कृतवान्. राम दिड् फैट् वित् रावण. अण्ड् सिमिलर्लि लक्ष्मणः रामेण सह वनं गतवान्. लक्ष्मणः वनं गतवान्. लक्ष्मण वेण्ट् टु फारेस्ट्. रामेण सह वित् राम, लक्ष्मणः रामेण सह वनं गतवान्. ई वेण्ट् वित् राम टु फारेस्ट्. अण्ड् अहं मित्रेण सह नाटकं पश्यामि. ऐ वाच् नाटकं वित् फ्रेण्ड्. अण्ड् सिमिलर्लि माता पुत्र्या सह कार्यं करोति. मदर् डस् द वर्क् वित् डाटर्. अण्ड् सिमिलर्लि जलेन विना, सो सः इस् वित्. अण्ड् वेन् वि यूस् सः, वि हाव् टु यूस् तृतीया फार्म्स्. तृतीया फार्म्स् आर् नथिङ्ग् बट् द इन्स्ट्रुमेण्टल् केस् फार्म्स्. अण्ड् फार् विना, विना मीन्स् वितौट्. जलेन विना जीवनं कठिनं. वितौट् वाटर् लैफ् इस् डिफिकल्ट्. अण्ड् मित्रेण विना अहं विद्यालयं न गच्छामि. वितौट् फ्रेण्ड् ऐ विल् नाट् गो टु स्कूल्. ऐ एम् नाट् गोयिङ्ग् टु स्कूल्. अण्ड् मधुरेण विना बालकः भोजनं न खादति. वितौट् स्वीट् बाय् डज़न्ट् ईट् भोजनं. अण्ड् सिमिलर्लि माता पुत्र्या विना देवालयं न गच्छति. मदर् वितौट् डाटर् शि विल् नाट् गो टु टेम्पल्. So these are the certain few examples, like few words like Saha and Vina, where we use these Tritiya forms like Ravanena, Ramena, Mitrena, Putriya, and similarly Jalena Vina, Mitrena Vina, Madurena Vina, Putriya Vina. So these are the few usages of Saha and Vina. Atra idanim sankshepaha, adyatana kakshayaha sankshepaha, the summary of today. अद्य वयम् अस्माभिः भविष्यत्कालस्य प्रयोगः दृष्टः. यदा बालकः गमिष्यति, बालिका गमिष्यति, एवम् अनन्तरम् आरभ्य इत्यस्य प्रयोगः अस्माभिः ज्ञातः. उदाहरणम् अद्य आरभ्य संस्कृतं पठामि, श्वः आरभ्य देवालयं गच्छामि, एवं वयं दृष्टवन्तः. अनन्तरं यदा तदा, यदा वृष्टिः अस्ति तदा अहं छत्रं नयामि, यदा अहं काश्मीरं गतवान् तदा तत्र शैत्यम् आसीत्, एतादृशानि उदाहरणानि वयं दृष्टवन्तः. अनन्तरमत्र सङ्ख्यासु लिङ्गभेदः, अत्र एकः एका एकं, तथैव द्वयं द्वयं द्वयं, त्रयः त्रयः, तिस्रः त्रीणि, चत्वारः चतस्रः चत्वारि, अनन्तरं पञ्च आरभ्य लिङ्गभेदः नास्ति इति वयं दृष्टवन्तः. अनन्तरं तृतीया विभक्ति अथवा तृतीया विभक्ति इत्युक्ते इन्स्ट्रुमेण्टल् केस् इति आङ्ग्लभाषया, तृतीया विभक्त्या कथं वाक्यरचनं भवति इति वयं दृष्टवन्तः. उदाहरणं रामः रावणेन सह युद्धं करोति, अथवा बालकः मद् चमसेन खादति, पिता स्यूतेन नयति, एवं वयं विभिन्न उदाहरणानि वयं दृष्टवन्तः. अनन्तरं सः विना इत्यस्य उपयोगः आङ्ग्लभाषया वित् वितौत् इति वयं वदामः. रामः रावणेन सह युद्धं करोति, बालकः मित्रेण सह गच्छति, अनन्तरं जलेन विना जीवनं कठिनम्, एतादृश उदाहरणानि वयं दृष्टवन्तः. अनन्तरम् अत्र एते सर्वे विषयाः सन्ति, तेषां सर्वेषामपि अभ्यासाः
अस्मिन् अभ्यासपुस्तके पुटसंख्याः सप्तचत्वारिंशत्तः त्रिपञ्चाशत्पर्यन्तम् अस्ति. सो देर् आल् दीस् एक्ससैसस् यु केन् फैन् इन् द वर्क् बुक् फ्रम् द पेज् नम्बर् 47 टु 53. सो दट्स् आल् फार् द टुडेस् सेशन्. अस्तु, धन्यवादः. वयम् अग्रिमकक्षायां वयं सर्वे मेलिष्यामः. Thank you all. Let us all meet again in the next class. Thank you.